नमो भगवते वासुदेवाय। चतुर्थः स्कन्धः अथ द्वितीयोऽध्यायः। विदुर उवाच भवेशीलवदां श्रेष्ठे दक्षो दुहितृवत्सलः विद्वेषमकरोत् कस्मात् अनादृत्यात्मजां सतीं कस्तं चराचरयुगुरुं निर्वैरं शान्तविग्रहम् आत्मारामं कथं द्वेष्टि जगदो दैवदं महत् एतदाख्याहि मे ब्रह्मन् जामादु श्वशुरस्य च विद्वेषस्तु यदप्राणां तत्यजेदुस्त्यजान् सति। मैत्रेय उवाच पुरा विश्वसृजां सत्रे समेधा परमर्षयः तदामरगणा सर्वे सानुगामुनयोऽग्नयः तत्र प्रविष्टमृषयो दृष्ट्वार्कमिव रोजिषा व्राजमानं विधिमिरं कुर्वन्तं तन्महस्तदः उदत्तिष्ठन् सदस्यास्ते स्वधिष्णेभ्यः सहाग्नयः हृदे विरिञ्जं शर्वं च तद्भासा क्षिप्तचेतसः सदः सत्पत्तिर्दक्षो भगवान् साधु सल्कृतः अजं लोकगुरुं नत्वा निषधा दत्तजाज्ञयाम् प्राङ्निषण्णं मृडं दृष्ट्वा नामृष्यत्तदनादृतः उवाच वामं चक्षुभ्याम् अभिवीक्ष्य दहन्निव श्रूयतां ब्रह्म ऋषयो मे सख देवा सहाग्नयः साधूनां ब्रुवदो वृत्तं नाज्ञानानच्चमत्सरात् अयं तु लोकपालानां यशोक्नो निरपत्रपः सद्भिराचरितपन्था येन स्तब्धेन भूतोषितः एष मे शिष्यतां प्राप्तो यन्मे दुहितुरग्रहीन् पाणिं विप्राग्निमुखतः सा विद्र्या इव साधुवत् गृहीत्वा मृगशाभाक्ष्याः पाणिमर्कडलोचनः प्रत्युत्थानाभिवादार्के वाचाप्यकृतनोचितम् लुप्तक्रियाया शुचये मानिने भिन्नसेतवे अनिच्छन्नप्यतां बालां शूद्रायैवोषधीं गिरं प्रेदावासेषु घोरेषु प्रेतैर्भूतगणैर्वृतः अडत्युन्मत्तवन्नग्नो व्युक्तकेशो हसन्दुदन् पिता भस्मृतस्नानः प्रेतस्रङ्गस्थिभूषणः शिवापदेशो ह्यविशो मत्तो मत्तजनप्रियः पदिप्रथमभूतानां तमो मात्रात्मकात्मनां तस्मा उन्मादनाधाय नष्टशौचाय दुष्कृते दत्ताबदमया साध्वी चोदिते परमेष्टिना मैत्रेय उवाच विनिर्द्यैवं स गिरिशमं प्रीतिवपदवस्थितं दक्षोधाप उपस्पृश्य क्रुद्धशक्तुं पचक्रमे अयं तु देवयजन इन्द्रोपेद्रादिभिर्भवः सह भागं न लभतां देवैर्देवगणादमः निषिध्यमानस सदस्य मुख्यैर्दक्षो गिरित्राय विसृज्य शापं तस्माद्विन्निष्क्रम्य बिवृद्धम् जगाम कौरव्य निजं निकेतनं विज्ञाय शापं गिरिशानुगागृह्णीर्इन्दीश्वरो रोषकषाय दूषितः दक्षाय शापं विससर्ज दारुणं ये चान्वमोदं स्तववाच्यतां द्विजाः य एतन्मर्त्यमुदिश्य भगवत्यप्रतिद्रुहि द्रुह्यत्यज्ञपृथक् दृष्टि सत्वदो विमुखो भवेत् गृहेषु कूटधर्मेषु सक्तो ग्राम्यः सुखेच्छयां कर्मतन्त्रं वितनुते वेदवादविपन्नधीः बुद्ध्या पराभिद्यायिन्या विस्मृतात्मगति पशुः स्त्रीकामोऽसोत्स्त्विरितदां दक्षो भस्मामुखोचिरात् विद्या बुद्धिरविद्यायां कर्ममय्यामसौ जडः संसरन्धये चादु अनुशर्वाममानिनं गिरश्रुताया पुष्पिण्या मधुगन्धेन भूरिणा मथ्ना चोन्मिथाताना सम्मुह्यन्द हरद्विषः सर्वदक्षो द्विजावृत्यै धृतविद्यादपो व्रताः वित्तदेहेन्द्रिया रामा या जगाविरचन्द्विहः
तस्यैवं दददः शापं श्रुत्वा द्विजकुलाय वै भृगुप्रत्यसृजच्छापं ब्रह्मदण्डं दुरत्ययं भवव्रतद्धरा ये च तान् समनुव्रताः पाखण्डिनस्ते भवतु सच्छास्त्रपरिपन्थिनः नष्टशौचा मूढधियो जडाभस्ता स्थितारिणः विशन्तु शिवदीक्षायां यत्र दैवं सुरासवं ब्रह्मच्च ब्राह्मणां चैव यद्यूयं परिनिन्दत सेतुं विधारणं पुंसाम् अधः पाखण्डमाश्रिताः एष एककिलोकानां शिवः पन्था सनातनः यं पूर्वे चानुसन्दस्युर्उल्प्रमाणं जनार्दनः तल्ब्रह्म परमं शुद्धं सदा वर्त्मत्सनातनं विगर्ह्य यादपाषण्डं दैवं वो यत्र भूतराट् मैत्रेय उवाच तस्यैवं वदतः शापं भृगो स भगवान् भवः निष्क्रामत्तदः किञ्चित् विमना इव न सानुगः तेऽपि विश्वसृजः सत्रं सहस्रपरिवत्सरान् संविधाय महेश्वास यत्रेज ऋषभो हरिः अप्लुत्यावभृतं यात्र गङ्गा यमुनयान्वितां विरजेनात्मना सर्वे स्वं स्वं धाम ययुत्सुकदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे दक्षशापो नाम द्वितीयोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।